श्रीगुरुभ्यो नमः। हरिः ओम्। अनुमत्यै पुरोडाशमष्टाकपालन्दर्भवति ये प्रत्यञ्च शम्याया अवशीयन्ते तन्नैरृतमेककपालम् इयं वा अनुमतिः इयन्निरृतिः नैरृतेन पूर्वेण प्रसरति पाप्मानमेव निरृतिं पूर्वान्निरवदयते एककपालो भवति एकधैव निरृतिर्निरवदयते यदहुत्वा गार्हपत्य ईयुः रुद्रो भूत्वा गिरनोत्थाय अध्वर्युञ्च यजमानञ्च हन्यात् वेहि स्वाहाहुतिञ्जुषाण इत्याह आहुत्यैवैनगो शमयति नार्तिमार्च्छत्यध्वर्युर्न यजमानः एकोल्मुखेन किन्ति तद्धिनिरृत्यै भागधेयम् इमान् दिशयन्ति एषा वै निरृत्यैदिक् स्वायामेव दिशि निरृतिर्निरवदयते स्वकृत इरिणे जुहोतिप्रदरे वा एतद्वै निरृत्या आयतनं स्व एवायतने निरृतिर्निरवदयते एष ते निरृते भाग इत्याह निर्दिशत्येवैनां भूते हविष्मत्यसीत्याह भूतिमेवोपावर्तते मुञ्चे मम गुंहस इत्याह अगुंहस एवैनं मुञ्चति अङ्गुष्ठाभ्यां जुहोति अन्तत एव निरृतिर्निरवदयते कृष्णौ वासः कृष्णदोषं दक्षिणा एतद्वै निरृत्यै रूपं रूपेणैव निरृतिर्निरवदयते अप्रतीक्षमागन्ति निरृत्या अन्तर्हित्यै स्वाहा नमोज इदं चकारेति पुनरेत्यगार्हपत्ये जुहोति आहुत्यैव तपस्यन्तो गार्हपत्यमुपावर्तन्ते आनुमतेन प्रचरति इयं वा अनुमतिः इयमेवास्मै राज्यमनुमन्यते धेनुर्दक्षिणा इमामेव धेनुं कुरुते आदित्यं चरन् निर्भवति उभयीष्वेव प्रजा स्वभिषिच्यते दैवीषु च मानुषीषु च वरो दक्षिणा वरो हि राज्यगुं समृद्ध्यै आज्ञा वैष्णवमेकादशकपालं निर्भवति अग्निः सर्वा देवताः विष्णुर्यज्ञः देवताश्चैव यज्ञञ्चावरुन्धे वामनो वही दक्षिणा यद्वहि तेनाग्नेयः यद्वामनः तेन वैष्णवः समृद्धिः अग्निशोमीजमेकादशकपालं निर्भवति अग्निशोमाभ्यां वा इन्द्रो वृत्रमहन्निति यदग्निशोमीजमेकादशकपालं निर्भवति वारत्रघ्नमेव विजित्यै हिरण्यं दक्षिणा समृद्ध्यै इन्द्रो वृत्रगुं हत्वा देवताभिश्चेन्द्रियेण च व्यार्ध्यत स एतमयीन्द्राग्नमेकादशकपालमपश्यत् तन्निरपपत् तेन वै स देवताश्चेन्द्रियञ्चावारुन्ध यदैन्द्राग्नमेकादशकपालं निर्भवति देवताश्चैव तेनेन्द्रियञ्च यजमानोऽवरुन्धे ऋषभो वही दक्षिणा यद्वहि तेनाग्नेयः यदृषभः तेन इन्द्रः समृद्धिः आग्नेयमष्टाकपालं निर्भवति ऐन्द्रं दधि यदाग्नेयो भवति अग्निर्वै यज्ञमुखं यज्ञमुखमेव वृद्धिं पुरस्तात् धत्ते यदैन्द्रं दधि इन्द्रियमेवावरुन्धे ऋषभो वही दक्षिणा यद्वहि तेनाग्नेयः यदृषभः तेन इन्द्रः समृद्धिः यावतीर्वै प्रजा ओषधीनामहुतानामाश्न्यन् ताः पराभवन् आग्रयणं भवति हुताद्याय यजमानस्यापराभावाय देवा वा ओषधीष्वाजिमजुः ता इन्द्राग्नी उदजयतां तावेतमैन्द्राग्नं द्वादशकपालं निरवर्णातां यदैन्द्राग्नो भवत्युज्जित्यै द्वादशकपालो भवति द्वादशमासाः संवत्सरः संवत्सरेणैवास्मा अन्नमवरुन्धे वैश्वदेवश्चरुर्भवति वैश्वदेवं वा अन्नमेवास्मै स्वदयति प्रथमजो वत्सो दक्षिणा समृद्धिः सौम्यग्विश्यामाकञ्चरन् निर्भवति सोमो वा अकृष्टपच्यस्य राजा अकृष्टपच्यमेवास्मै स्वदयति वासो दक्षिणा सौम्यगुं हि देवतया वासः समृद्धिः सरस्वत्यै चरुन् निर्भवति सरस्वते चरुं मिथुनमेवावरुन्धे मिथुनो गावो दक्षिणा समृद्धिः एति वा एष यज्ञमुखादृध्याः एति वा एष यज्ञमुखादृध्याः योऽग्नेर्देवताया एति अष्टावेतानि हवेगुंषि भवन्ति अष्टाक्षरा गायत्री गायत्रोऽग्निः तेनैव यज्ञमुखादृध्या अग्नेर्देवतायैनीति वैश्वदेवेन वै प्रजापतिः प्रजा असृजत ताः सृष्टान् प्राजायन्त सोऽग्निरकामयत अहमिमाः प्रजनयेयमिति स प्रजापतयेषु च मदधात् सोऽशोचत् प्रजामिच्छमानः तस्माद्यञ्च प्रजा भुनक्ति यञ्चन ता बभूषोचतः प्रजामिच्छमानौ ता स्वग्निमप्यसृजत् ता अग्निरध्ययीत् सोमो रेतो दधात् सविता प्रातनयत् सरस्वती वाचमदधात् पूषा पोषयत् ते वा एते त्रिसंवत्सरस्य प्रयुज्यन्ते ये देवाः पुष्टिपतयः संवत्सरो वै प्रजापतिः संवत्सरेणैवास्मै प्रजाः प्राजनयत् ताः प्रजा जाता मरुतो घ्नन् अस्मानपि न प्रायुक्षतेति स एतं प्रजापतिर्मारुतगुं सप्तकपालमपश्यत् तन्निरवपत् ततो वै प्रजाभ्यो कल्पत इन्मारुतो
यज्ञार्तो निरुप्यते यज्ञस्य क्लिप्त्यै प्रजानामघाताय सप्तकपालो भवति सप्तगणा वै मरुतः गणश एवास्मै विषं कल्पयति स प्रजापतिरशोचत् याः पूर्वाः प्रजा असृक्षि मरुतस्ता अवधिशुः कथमपरासृजेयेति तस्य शुष्म आण्डं भूतन्निरवर्तत तद्व्युदहरत् तदपोषयत् तत्प्राजायत आण्डस्य वा एतद्रूपं यदामिक्षा यद्व्युद्धरति प्रजा एव तद्यजमानः पोषयति वैश्वदेव्यामिक्षा भवति वैश्वदेव्यो वै प्रजाः प्रजा एवास्मै प्रजनयति वाजिनमानयति प्रजास्वेव प्रजातासुरेतो दधाति द्यावा पृथिव्य एककपालो भवति प्रजा एव प्रजाता द्यावा पृथिवीभ्यामुभयतः परिगृह्णाति देवासुराः संयुक्ता आसन् सोऽग्निरब्रवीत् मामग्रे यजत मया मुखेनासुरान् जेष्यथेति मां द्वितीयमिति सोमो अब्रवीत् मया राज्ञा जेष्यथेति मां तृतीयमिति सविता मया प्रसूता जेष्यथेति मां चतुर्थीमिति सरस्वती इन्द्रियं वोहन्धा आस्यामीति मां पञ्चममिति पूषा मया आप्रतिष्ठया जेष्यथेति ते अग्निनामुखेनासुरान् जयन् सोमेन राज्ञा सवित्रा प्रसूताः सरस्वतीन्द्रियमदधात् पूषा प्रतिष्ठासीत् ततो वै देवा व्यजयन्त यदेतानि हवेगुंषि निरुप्यन्ते विजित्यै नोत्तरवेदिमुपवपति पशवो वा उत्तरवेदिः अजाता इव ह्येतरिः पशवः त्रिविर्बर्हिर्भवति माता पिता पुत्रः तदेव तन्मिथुनम् उल्बङ्गर्भो जरायो तदेव तन्मिथुनं त्रेधा बर्हिः सन्नद्धं भवति त्रय इमे लोकाः एष्वेव लोकेषु प्रतितिष्ठति एकधा पुनः सन्नद्धं भवति एक इव ह्ययं लोकः अस्मिन्नेव तेन लोके प्रतितिष्ठति प्रसुवो भवन्ति प्रथमजामेव पुष्टिपवरुन्धे प्रथमजो वत्सो दक्षिणासवृद्धिः पृषदाज्यं गृह्णाति पशवो वै पृषदाज्यं पशूनेवावरुन्धे पञ्चगृहीतं भवति पाङ्क्ता हि पशवः बहुरूपं भवति बहुरूपा हि पशवः समृद्धिः अग्निं बन्धन्ति अग्निमुखा वै प्रजापतिः प्रजा असृजत यदग्निं बन्धन्ति अग्निमुखा एव तत्प्रजा यजमानसृजते नवप्रयाजा युज्यन्ते नवानुयाजाः अष्टौ हविगुंषि द्वावाघारौ द्वावाज्यभागौ त्रिपुंशत्सम्पद्यन्ते त्रिपुंशदक्षरा विराट् अन्नं विराट् विराजैवान्नाद्यमवरुन्धे यजमानो वा एककपालः तेज आज्यं यदेककपाल आज्यमानयति यजमानमेव तेजसा समर्थयति यजमानो वा एककपालः पशव आज्यं यदेककपाल आज्यमानयति यजमानमेव पशुभिः समर्थयति यदल्पमानयेत् अल्पा एनं पशवो भुञ्जन्त उपतिष्ठेरन् यद्बह्वानयेत् बहव एनं पशवो भुञ्जन्त उपतिष्ठेरन् बह्वानि याभिः पृष्ठं कुर्यात् बहव एवैनं पशवो भुञ्जन्त उपतिष्ठन्ते यजमानो वा एककपालः यदेककपालस्यावद्येत् यजमानस्यावद्येत् उद्ध्वामाद्येद्यजमानः प्रवामीयेत सकृदेव होतव्यः सकृदिवहि सुवर्गो लोकः हुत्वाभिजुहोति यजमानमेव सुवर्गं लोकं गमयित्वा तेजसा समर्थयति यजमानो वा एककपालः सुवर्गो लोक आहवनीयः यदेककपालमाहवनीये जुहोति यजमानमेव सुवर्गं लोकं गमयति यद्धस्तेन जुहुयात् सुवर्गाल्लोकाद्यजमानमवविध्येत् सृजा जुहोति सुवर्गस्य लोकस्य समष्टि यत्प्राङ् पद्येत देवलोकमभिजयेत् यद्दक्षिणापितृलोकं यत्प्रत्यक रक्षागुंसि जक्त्यगुं हन्युः यदुदङ् मनुष्यलोकमभिजयेत् प्रतिष्ठितो होतव्यः एककपालं वै प्रतितिष्ठन्तं द्यावा पृथिवी अनुप्रतितिष्ठतः द्यावा पृथिवी ऋतवः ऋतून् यज्ञः यज्ञं यजमानः यजमानं प्रजाः तस्मात् प्रतिष्ठितो होतव्यः वाजिनो यजति अग्निर्वाजुः सूर्यः ते वै वाजिनः तानेव तद्यजति अथो खल्वाहुः छन्दागुंसि वै वाजिन इति तान्येव तद्यजति ऋक्सामेवा इन्द्रस्य हरिसोमपानो तजोः परिधय आधानं वाजिनं भागधेयं यदप्रहृत्य परिधिं जुहुयात् अन्तराधानाभ्यां घासं प्रयच्छेत् प्रहृत्य परिधिं जुहोति यदाधानाभ्यामेव घासं प्रयच्छति बर्हिषि विषिञ्चन् वाजिनमानयति प्रजा वै बर्हिः रेतो वाजिनं प्रजास्वेव रेतो दधाति समुपभूय भक्षयन्ति एतत्समपीठाह्येते अथो आत्मन्नेव रेतो दधते यजमान उत्तमो भक्षयति पशवो वै वाजिनं यजमान एव पशून् प्रतिष्ठापयन्ति प्रजापतिः सविता भूत्वा प्रजा असृजत ता एनमत्यमन्यन्त ता अस्मादपा आक्रामन् ता वरुणो भूत्वा प्रजावरुणेनाग्राहयत् ताः प्रजावरुणगृहीताः प्रजापतिं पुनरुपाधावन्नाथमिच्छमानाः स एतान् प्रजापतिर्वरुणप्रघासान् पश्यत् तान् निरवपत्
तैर्वै स प्रजावरुणपाशादमुञ्चत् यद्वरुणप्रघासानि रुप्यन्ते प्रजानामवरुणग्राहाय तासां दक्षिणो बाहुर्न्यक्न आसीत् सव्यः प्रसृतः स एतान् द्वितीयान् दक्षिणतो वेदि मुदहन् ततो वै स प्रजानां दक्षिणं बाहुं प्रासारयत् यद्वितीयान् दक्षिणतो वेदि मुद्धन्ति प्रजानामेव तद्यजमानो दक्षिणं बाहुं प्रसारयति तस्माच्चातुर्मास्य याज्यमुष्मिल्लोक उभया बाहुः यज्ञाभिजितगह्यस्य प्रथमात्राद्वेदी असम्भिन्ने भवतः तस्मात् प्रथमात्रं विपुंसौ उत्तरस्यां वेद्यामुत्तरवेदिमुपवपति पशवो वा उत्तरवेदिः पशूनेवावरुन्धे अथो यज्ञपुरुषोऽनन्तरित्यै एतत् ब्राह्मणान्येव पञ्चहविगुंषि एतत् ब्राह्मण ऐन्द्राग्नः अथेष ऐन्द्राग्नो भवति प्राणापानो वा एतौ देवानां यदिन्द्राग्नी यदैन्द्राग्नो भवति प्राणापानावेवावरुन्धे ओजोबलं वा एतौ देवानां यदिन्द्राग्नी यदैन्द्राग्नो भवति ओजोबलमेवावरुन्धे मारुत्यामिक्षा भवति वारुण्यामिक्षा मेषी च मेषश्च भवतः मिथुना एव प्रजावरुणपाशान् मुञ्चति लोमशो भवतो मे ध्यत्वाय शमीपर्णान्युपवपति घासमेवाभ्यामपि गच्छति प्रजापतिमन्नाद्यन्नोपानमत् स एतेन शतेन हविषान्नाद्यपवारुन्ध यत्परश्शतानि शमीपर्णानि भवन्ति अन्नाद्यस्यावरुद्ध्यै सौम्यानि वै करीराणि सौम्या खलु वा आहुतिर्दिवो वृष्टिञ्च्यावयति यत्करीराणि भवन्ति सौम्यजैवाहुत्या दिवो वृष्टिपवरुन्धे काय एककपालो भवति प्रजानां कन्त्वाय प्रतिपूरुशङ्करं भपात्राणि भवन्ति जाता एव प्रजावरुणपाशान् मुञ्चति एकमतिरिक्तं जनिष्यमाणा एव प्रजावरुणपाशान् मुञ्चति उत्तरस्यां वेद्यामन्यानि हविगुंषि सारयति दक्षिणायां मारुतीम् अपधुरमेवैनाजुनक्ति अथो ओज एवासामपहरति तस्माद् ब्रह्मणश्च क्षत्राच्च विशोऽन्यतोपक्रमिणीः मारुत्या पूर्वया प्रचरति अनृतमेवावयजते वारुण्योत्तरया अन्तत एव वरुणमवयजते यदेवाध्वर्युः करोति तत्प्रतिप्रस्थाता करोति तस्माद्यच्छ्रेयान् करोति तत्पापीयान् करोति पत्नीं वाचयति मेध्यामेवैनां करोति अथो तप एवैनामुपनयति यज्जारगुं सन्तन्न प्रब्रूयात् प्रियं ज्ञातिगोरुन्ध्यात् असौ मे जार इति निर्दिशेत् निर्दिश्यैवैनं वरुणपाशेन ग्राहयति प्रघास्यान हवामः इति पत्नी बुदानयति अह्वतैवैनां सुभगे काम्पीलवासिनीत्याह तप एवैनामुपनयति सुवर्गे लोके यत्पत्नीपरोनुवाक्यामब्रूयात् निर्वीर्यो यजमानस्यात् यजमानोऽन्वाह आत्मन्नेव वीर्यन्धत्ते भूव्याज्यागुं सवीर्यत्वाय यद्ग्रामे यदरण्य इत्याह यथोदितमेव वरुणमवयजते यजमानदेवत्यो वा आहवनीयः भ्रातृव्यदेवत्यो दक्षिणः प्रघास्यान हवामः इति पत्नी बुदानयति अह्वतैवैनां यत्पत्नीपरोनुवाक्यामब्रूयात् निर्वीर्यो यजमानस्यात् यजमानोऽन्वाह आत्मन्नेव वीर्यन्धत्ते उभव्याज्यागुं सवीर्यत्वाय यद्ग्रामे यदरण्य इत्याह यथोदितमेव वरुणमवयजते यजमानदेवत्यो वा आहवनीयः भ्रातृव्यदेवत्यो दक्षिणः यदाहवनीये जुहुयात् यजमानं वरुणपाशेन ग्राहयेत् दक्षिणेऽग्नौ जुहोति भ्रातृव्यमेव वरुणपाशेन ग्राहयति शूर्पेण जुहोति अन्यमेव वरुणमवयजते शीर्षन्नधिनिधाय जुहोति शीर्षत एव वरुणमवयजते प्रत्यङ्तिष्ठं जुहोति शीर्षत एव वरुणमवयजते प्रत्यङ्तिष्ठं जुहोति प्रत्यङ्गेव वरुणपाशान्निर्मुच्यते अक्रन् कर्म कर्मकृत इत्याह देवानृणन्निरपदाय अनृणाग्रहानुपप्रेते दिवावै तदाह वरुणगृहीतं वा एतद्यज्ञस्य यद्यजुषा गृहीतस्यातिरिच्यते तुषाश्च निष्कासश्च तुषैश्च निष्कासेन चावभृथमवैति वरुणगृहीतेनैव वरुणमवयजते अपोवभृथमवैति अप्सु वै वरुणः साक्षादेव वरुणमवयजते प्रतिगितो वरुणस्य पाश इत्याह वरुणपाशादेव निर्मुच्यते अप्रतीक्षमागन्ति वरुणस्यान्तर्हित्यै एधोऽस्येधिषीमहीत्याह समिधैवाग्निन्नमस्यन्त उपायन्ति तेजोऽसि तेजोमजिधेहीत्याह तेज एवात्मन्धत्ते देवासुराः संयुक्ता आसन् सोऽग्निरब्रवीत् ममेजमनी कवची तनूः तां प्रीणीत अथासुरा नभिभविष्यथेति ते देवा अग्रजेनी कवते पुरोडाशमष्टाकपालन्दिरपपन्
सोऽग्निरनीकवान् स्वेन भागधेयेन प्रीतः चतुर्धानीकान्यजनयत ततो देवा अभवन् परासुराः यदग्निजेनीकवते पुरोडाशमष्टाकपालन् निर्वपते अग्निमेवानीकवन्तः स्वेन भागधेयेन प्रीणाति सोऽग्निरनीकवान् स्वेन भागधेयेन प्रीतः चतुर्धानीकानि जनयते असौ वा आदित्योऽग्निरनीकवान् तस्य रश्मयोनीकानि साकुकुं सूर्येणोद्यता निर्वपति साक्षादेवास्मा अनीकानि जनयति ते सुराः पराजिता जन्तः या वा पृथिवी उपाश्रयन् ते देवामरुद्भिः सान्तपदेभिश्चरन् निरपपन् तान् या वा पृथिवीभ्यामेवोभयतः समतपन् यन्मरुद्भिः सान्तपदेभिश्चरन् निर्वपति या वा पृथिवीभ्यामेव तदुभजतो यजमानो भ्रातृव्यान् सन्तपति मध्यन्दिने निर्वपति तर्हि हितेक्ष्निष्ठन्तपति चरुद्भवति सर्वत एवैनान् सन्तपति ते देवाश्वो विजयिनः सन्तः सर्वासान् दुग्धे गृहमेधीयञ्चरुन्निरपपन् आशिता एवाद्योपवसाम कस्य वा हेदं कस्य वाश्वो भवितेति स श्रुतोऽभवत् तस्याहुतस्य नाश्न्यन् न हि देवा अहुतस्याश्न्यन्ति ते ब्रुवन् कस्मा इमगुंहोष्याम इति मरुद्भ्यो गृहमेधिभ्य इत्यब्रुवन् तं मरुद्भ्यो गृहमेधिभ्यो जुहवुः ततो देवा अभवन् परासुराः यस्यैवं विदुषो मरुद्भ्यो गृहमेधिभ्यो गृहे जुह्वति भवत्यात्मना परास्य भ्रातृव्यो भवति यद्वै यज्ञस्य पाकत्रा क्रियते पशव्यन्तत् पाकत्रा वा एतत् क्रियते यन्नेध्वा बर्हिर्भवति न सामिधेनीरन्वाः न प्रयाजा युज्यन्ते नानो याजाः एवं वेद पशुमान् भवति आज्यभागौ यजति यज्ञस्यैव चक्षुषी नान्तरेति मरुतो गृहमेधिनो यजति भागधेयेनैवैनान् समर्थयति अग्निग्स्विष्टकृतं यजति प्रतिष्ठित्यै इडान्तो भवति पशवो वा इडा पशुष्वेवोपरिष्टात् प्रतिष्ठति यत्पत्नी गृहमेधीयस्याश्नीयात् गृहमेध्येव स्यात् वित्वस्य यज्ञरुध्येत यन्नाश्नीयात् अगृहमेधी स्यात् नास्य यज्ञोऽव्यर्थ्येत प्रतिवेशं भजेयुः तस्याश्नीयात् गृहमेध्येव भवति नास्य यज्ञोऽव्यर्थ्यते ते देवा गृहमेधीयेनेष्ट्वा आशिता अभवन् आञ्जत भिञ्जत अनुवत्सानवासयन् तेभ्योऽसुराः क्षुधं प्राहिण्वन् सा देवेषु लोकमवित्वा असुरान् पुनरगच्छत् गृहमेधीयेनेष्ट्वा आशिता भवन्ति आञ्जते भिञ्जते अनुवत्सान् वासयन्ति भ्रातृव्यायैव तद्यजमानः क्षुधं प्रहिणोति ते देवा गृहमेधीयेनेष्ट्वा इन्द्राय निष्कासन् यदधुः अस्मानेव इन्द्रो निहितभाग उपावर्तितेति तानिन्द्रो निहितभाग उपावर्तत गृहमेधीयेनेष्ट्वा इन्द्राय निष्कासन् निदध्यात् इन्द्र एवैनन्निहितभाग उपावर्तते गार्हपत्ये जुहोति भागधेयेनैवैनगुं समर्थयति ऋषभमाह्वयति वषट्कार एवास्य सः अथो इन्द्रियमेव तद्वीर्यं यजमानो भ्रातृव्यस्य वृङ्क्ते इन्द्रो वृत्रगुं हत्वा परां परावतमगच्छत् अपाराधमिति मन्यमानः सोऽब्रवीत् क इदं वेदिष्यतीति ते ब्रुवन् मरुतो वरं वृणामहि अथ वयं वेदाम अस्मभ्यमेव प्रथमगुं हविर्निरुप्याता इति त एन मध्ये क्रीडन् तत्क्रीडिनां क्रीडित्वं यन्मरुद्भिः क्रीडिभ्यः प्रथमगुं हविर्निरुप्यते विदित्यै साकुगुं सौर्येणोद्यता निर्वपति एतस्मिन् वै लोक इन्द्रो वृत्रमहन् समृद्धि एतद्ब्राह्मणान्येव पञ्च हविगुंषि एतद्ब्राह्मण ऐन्द्राग्नः अथैष ऐन्द्रश्चरुद्भवति उद्धारं वा एतमिन्द्र उदहरत वृत्रगुं हत्वा अन्यासु देवतास्वधि यदेष ऐन्द्रश्चरुद्भवति उद्धारमेव ते यजमान उद्धरते अन्यासु प्रजास्वधि वैश्वकर्मण एककपालो भवति विश्वान्येव तेन कर्माणि यजमानो वरुन्धे वैश्वदेवेन वै प्रजापतिः प्रजा असृजत तावरुणप्रघासैर्वरुणपाशादमुञ्चत् साकमेधैः प्रत्यस्थापयत् त्र्यम्बकैरुद्रन्निरवादयत पितृयज्ञेन सुवर्गल्लोकमगमयत् यद्वैश्वदेवेन यजते प्रजा एव तद्यजमानसृजते तावरुणप्रघासैर्वरुणपाशान्मुञ्चति साकमेधैः प्रतिष्ठापयति त्र्यम्बकैरुद्रन्निरवदयते पितृयज्ञेन सुवर्गल्लोकं गमयति नक्षिणतः प्राचीना वीति निर्वपति नक्षिणावृद्धिपितॄणाम् अनादृत्य तत् उत्तरत एवोपवीय निर्वपेत् उभये हि देवाश्च पितरश्चेज्यन्ते अथो यदेव दक्षिणार्धेधिश्रियते तेन दक्षिणावृत् सोमाय पितृपते पुरोडाशुगुं षट्कपालं निर्वपति संवत्सरो वै सोमः पितृवान् संवत्सरमेव तद्यजति संवत्सरमेव प्रीणाति पितृभ्यो बर्हिषद्भ्यो धानाः मासा वै पितरो बर्हिषदः मासानेव प्रीणाति यस्मिन् वारतौ पुरुषः प्रमीयते सोऽस्यामस्मिन् लोके भवति बहुरूपा धाना भवन्ति अहोरात्राणामभिजित्यै
पितृभ्योऽग्निश्वात्तेभ्यो मन्थम् अर्धमासा वै पितरोऽग्निश्वात्ताः अर्धमासानेव प्रीणाति अभिवान्याजी दुग्धे भवति सा हि पितृदेवत्यन्दुहे यत्पूर्णं तन्मनुष्याणाम् उपर्यर्धो देवानाम् अर्धः पितॄणाम् अर्ध उपमन्थति अर्धो हि पितॄणाम् एकजोपमन्थति एका हि पितॄणाम् दक्षिणोपमन्थति दक्षिणावृद्धिपितॄणाम् अनारभ्योपमन्थति तद्धि पितॄन् गच्छति इमान् दिशं वेदि मुद्धन्ति उभये हि देवाश्च पितरश्चेज्यन्ते चतुस्रक्तर्भवति सर्वाह्यनुदिशः पितरः अखाता भवति खाता हि देवानाम् मध्यतोऽग्निराधीयते अन्ततो हि देवानामाधीयते वर्षीजादिभवति व्यावृत्यै परिश्रयति अन्तर्हितो हि पितृलोको मनुष्यलोकात् यत्परुषिदिनं तद्देवानाम् यदन्तरा तन्मनुष्याणां यत्समूलं तत्पितॄणां समूलं बर्हिर्भवति व्यावृत्यै दक्षिणास्त्रीणाति दक्षिणावृद्धिपितॄणां त्रिःपर्येति तृतीयैव इतो लोके पितरः तानेव प्रीणाति त्रिः पुनः पर्येति षट् सम्पद्यन्ते षड्वा ऋतवः ऋतूनेव प्रीणाति यत्प्रस्तरं यजुषा गृह्णीयात् प्रभाजुको यजमानः स्यात् यन्न गृह्णीयात् अनायतनः स्यात् तूष्णीमेव न्यस्येत् न प्रभाजुको भवति नानायतनः यत्रीन् परिधीन् परिदध्यात् मृत्युनायजमानं परिगृह्णीयात् यन्न परिदध्यात् रक्षागुंसि यज्ञगुंहन्योः द्वौ परिधि परिदधाति रक्षसामपहत्यै अथो मृत्योरेव यजमानमुत्सृजति यत्रेणि त्रीणि हविगिष्युदाहरेयोः यत्रेणि त्रीणि हविगिष्युदाहरेयोः णकार ठकार यत्रेणि त्रीणि हविगिष्युदाहरेयोः त्रयस्त्रय एषागुं साकं प्रमीजेरन् एकैकमनूचीना अन्युदाहरन्ति एकैक एवैषामन्मञ्चः प्रमीयते कशिपु कशिपव्याय उपबर्हणमुपबर्हण्याय आञ्जनमाञ्जन्याय अभ्यञ्जनमभ्यञ्जन्याय यथा भागमेवैनान् प्रीणाति अग्नजे देवेभ्यः पितृभ्यः समिध्यमानाजानुब्रूहीत्याह उभये हि देवाश्च पितरश्चेज्यन्ते एकामन्वाः एका हि पितॄणां त्रिरन्वाः त्रिरिहि देवानाम् आघारावाघारयति यज्ञपुरुषोरनन्तरित्यै नारिषेयं वृणीते नहोतारं यदारिषेयं वृणीत यद्धोतारं प्रमाजिको यजमानः स्यात् प्रमाजिको होता तस्मान्न वृणीते यजमानस्य होतर्गोपीठाय अपबर्हिषः प्रयाजान् यजति प्रजा वै बर्हिः प्रजा एव मृत्योरुत्सृजति आज्यभागौ यजति यज्ञस्यैव चक्षुषीनान्तरेति मरुतो गृहमेधिनो यज्ञस्यैव चक्षुषीनान्तरेति प्राचीनावीति सोमं यजति पितृदेवत्या हि एषा हुतिः पञ्चकृत्वो वद्यति पञ्चह्येता देवताः द्वे पुरोनुवाक्ये याज्या देवतावषट्कारः ता एव प्रीणाति सन्ततपवद्यति ऋतूनागुं सन्दत्यै परैवैभ्यः पूर्वजा पुरोनुवाक्यजाः प्रणयति द्वितीयया गमयति याज्यजा तृतीयैव इतो लोके पितरः अन्ध एवैनान् पूर्वजा पुरोनुवाक्यजात्यानयति रात्रियै द्वितीयजा ऐवैनान् याज्यजा गमयति दक्षिणतो वदाय उदङ्गतिक्रामति व्यावृत्यै आस्वधेत्याश्रावयति अस्तु स्वधेति प्रत्याश्रावयति स्वधानम इति विषट्करोति स्वधाकारो हि पितॄणां सोममग्रे यजति सोमप्रियाजा हि पितरः सोमं पितृमन्तं यजति संवत्सरो वै सोमः पितृमान् संवत्सरमेव तद्यजति पितॄन् बर्हिषदो यजति एवं यज्वानः ते पितरो बर्हिषदः तानेव तद्यजति पितॄन् निश्वात्तान् यजति एवा अयज्वानो गृहमेधिनः ते पितरो निश्वात्ताः तानेव तद्यजति अग्निं कप्यवाहनं यजति एव पितॄणामग्निः तमेव तद्यजति अथो यथा निग्स्विष्टकृतं यजति तादृगेव तत् एतत्ते तत् ये चत्वामन्विति तिसृषु स्रक्तिषु निदधाति तस्मादा तृतीयात् पुरुषान्नाम न गृह्णन्ति एतावन्तो हि ज्यन्ते अत्र पितरो यथा भागं मन्दध्वमित्याह क्लीका हि पितरः उदञ्चो निष्क्रामन्ति एषा वै मनुष्याणान्दिक् स्वामेव तद्दिशमनु निष्क्रामन्ति आहवनीयमुपतिष्ठन्ते ज्ञेवास्मै तद्धृमते यत्सत्याहवनीये अथान्यत्र चरन्ति आतमितोरुपतिष्ठन्ते अग्निमेवोपदृष्टारं कृत्वा पितॄन्निरवदयन्ते अन्तं वा एते प्राणानां गच्छन्ति आतमितोरुपतिष्ठन्ते सुसन्दृशन्त्वा वयमित्याह प्राणो वै सुसन्दृक् प्राणमेवात्मन् दधते यो जान्विन्द्रते हरि इत्याह प्राणमेव पुनरयुक्त अक्षन्नमीमदन्तहीति गारः पत्यमुपतिष्ठन्ते अक्षन्नमीमदन्ताथत्वोपतिष्ठामः इति वा वीतदाह अमीमदन्तपितरः सौम्या इत्यभिप्रपद्यन्ते अमीमदन्तपितरो थत्वाभिप्रपद्यामः इति वा वीतदाह अपः परिषिञ्जति मार्जयत्येवैनान्
अथो तर्पयत्येव तृप्यति प्रजया पशुभिः एवं वेद अपबर्हिषावनु याजौ यजति प्रजा वै बर्हिः प्रजा एव मृत्योरुत्सृजति चतुरः प्रयाजान् यजति द्वावनु याजौ षट् सम्पद्यन्ते षड्वार्तवः ऋतूनेव प्रीणाति न पत्न्यन्वास्ते न संयाजयन्ति यत्पत्न्यन्वासीत यत्संयाजयेयुः प्रवाजिका स्यात् तस्मान्नान्वास्ते न संयाजयन्ति पत्न्यै गोपीठाय प्रतिपूरुषमेककपालान् निर्पपति जाता एव प्रजारुद्रान् निरवदयते एकमतिरिक्तं च निष्यमाणा एव प्रजारुद्रान् निरवदयते एककपाला भवन्ति एकथैव रुद्रन् निरवदयते नाभिघारयति यदभिघारयेत् नाभिघारयति यदभिघारयेत् अन्तरवचारिणगो रुद्रं कुर्यात् एकोल्मुखेन यन्ति तद्भिरुद्रस्य भागधेयम् इमान् दिशयन्ति एषा वै रुद्रस्य दिक् स्वायामेव दिशि रुद्रं निरवदयते रुद्रो वा अपशुकाया आहुत्यैना तिष्ठत असौ ते पशुरिति निर्दिशेद्यन्द्विष्यात् यमेव द्वेष्टि तमस्मै पशुं निर्दिशति यदि न द्विष्यात् आखुस्ते पशुरिति ब्रूयात् न ग्राम्यान् पशून् हिनस्ति नारण्यान् चतुष्पथे जुहोति एष वा अग्नीनां पड्बीशो नाम अग्निवत्येव जुहोति मध्यमेन पर्णेन जुहोति सृक्षेषा अथो खलु अन्तमेनैव होतव्यम् अन्तत एव रुद्रं निरवदयते एष ते रुद्रभागः सहस्वस्राम्बिकयेत्याह शरद्वा अस्याम्बिका स्वसा तया वा एष हिनस्ति यगो हिनस्ति तयैवैनगो सह शमयति भेषजङ्गव इत्याह यावन्त एव ग्राम्याः पशवः तेभ्यो भेषजं करोति अवा आम्बरुद्रमदिमहीत्याह आशिषमेवैतामाशास्ते त्र्यम्बकं यजामः इत्याह मृत्योर्मुक्षीजमामृतादिति वावी तदाह उत्किरन्ति भगस्य लीप्सन्ते मूते कृत्वा सजन्ति यथा च नञ्यते वसङ्करोति तादृगेव तत् एष ते रुद्रभाग इत्याह निरवत्यै अप्रतीक्षमागन्ति अपः परिषिञ्चति रुद्रस्यान्तर्हित्यै प्रवा एषोऽस्माल्लोकाच्यवन्ते ये प्रवा एतेः स्माल्लोकाच्यवन्ते ये त्र्यम्बकैश्चरन्ति आदित्यञ्चरुं पुनरेत्य निर्भवति इयं वा अदितिः अस्यामेव प्रतितिष्ठन्ति अनुमत्यै प्रतितिष्ठन्ति हरिः ओम्।